बृहस्पति देवता हृदयन्यासे जपे विनियोगः। ॐ मनोज्योतिरे सुखदामादश बृहस्पतिर्जनमिमन्दनो परिष्ठं जनगुं समिमन्ददातु विश्वे देवाशयमादयन्तामो प्रतिष्ठा। ॐ हृदयाय नमः। ॐ अमोद्यकृतिमन्त्रस्य पूदकविष्टिरालिस्य अग्निर्देवता त्रिष्टुप्छन्दः जपे विनियोगः। ॐ अमोद्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखाशम्म जह्वा इव प्रवयामुज्जिहानाः प्रवाणव शिशतेनाकमसों शिरसे स्वाहा। ॐ मूर्धानमिति मन्त्रस्य भारद्वाजऋष्यग्निदेवता त्रिष्टुप्छन्दः शिखान्यासे विनियोगः। ॐ मूर्धानं दिवो वरतिं पृथिव्या वैश्वानरमित आजातमग्निम् कविगुं सम्राजमतीतिं जनानमासन्नपात्रं जनयन्त देवाः। ॐ शिखाय वौषकः। ॐ मर्माणिति मन्त्रस्य प्रतिरथ ऋषि मर्माणि देवता विराट छन्द कवच न्यासे जपे विनियोगः। ॐ मर्माणि ते वर्मणा साधयामि सोमस्ता राजानितेनानुवसाम पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु। ॐ कवचाय हुं। ॐ विश्वतक्षचक्षुरिति मन्त्रस्य विश्वकर्मा भौमन् ऋषि विश्वकर्मा देवता त्रिष्टुप् छन्द नेत्रन्यासे जपे विनियोगः। ॐ विश्वतक्षक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात संबाहुव्यन्तमतिशं पदत्रहृद्यावभूमि जनयन्त देव एक। ॐ नेत्रत्रयाय वौषट्। ॐ मानस्तोकिति मन्त्रस्य परमेष्टि ऋषि एकरुद्रो देवता जगति छन्द अस्त्रन्यासे जपे विनियोगः। ॐ मानस्तोकेतनये मान आयुखी मानो गोगुमानो अश्वे भुरीरिखा मानो वीरानुदभामिनो वदिरेह विमन्तः शतमित्वा हवामयस्त्राय फट्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसां रत्नाकल्पोदनाङ्गं वरसुमृगवराभीत्यस्तं प्रसन्नं पदमासीनं समन्तास्तुतमवरगणे व्यग्रकृतिं वसानं विश्वाद्यं विश्ववेदं निखिलवयहरं पञ्चवक्त्रं त्रिणे विश्वेश्वराय नरकाण।